ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो महावः ताम आवह जातवेदो लक्ष्मीं मनपगामनिं यस्यां हिरण्यं विन्देयं गावश्यं पुरुषानहम् अश्वपूर्वां दधमद्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपमुखे श्रीमान् देवीजुषदा तां सूत्रितां हिरण्यप्राकारां भागां ज्वलन्तीं दीप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपौवहे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मनीमीं शरणं प्रपद्ये लक्ष्मीर्मेनस्य तां स्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थौ वृक्षोऽथविल्लभः तस्य फलानि तपसानुबन्तो या अन्तरायाश्च वाया अलक्ष्मी उपेतु मां देवशः कीर्तिश्च मणिना सह प्रादुर्भूतो तु राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे च्युत्पिपाशामलां देशामलक्ष्मीं नाशयाम्यहम् अभूतिम् अस्मरिद्धिं च सर्वां नृणुमे गृहात् गन्धद्वारां दुरादष्टां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां तामिहोपवहे श्रियम् मनसः कामवाकोतिं वाच सत्यमसि मयि पशूनारूपमन्यश्च मयि श्रीस्त्रियतां यश कर्दमेन प्रजाभूता मयि सम्भव कर्दमाश्रयं वासय मे कुले मातरं पद्ममालिनीम् आपस्पृशन्तु स्निग्धानि चिकलितावत मे गृहे निज देवीं मातरं त्रयं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः करणीं यष्टिं सुवर्णा हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो महावः ताम आवह जातवेदो लक्ष्मीं मनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दासोऽस्त्वानविन्देयं पुरुषानः या शुचीक्रियतो भूत्वा जुहुयादाजमन्वहम् सूक्तं पञ्चदशसञ्च श्रीकामः सततं जपेत् महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो महावः ताम आवह जातवेदो लक्ष्मीं मनपगामनिं यस्यां हिरण्यं विन्देयं गावश्यं पुरुषानहम् अश्वपूर्वां दधमद्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपमुखे श्रीमान् देवीजुषदा तां सूत्रितां हिरण्यप्राकारां भागां ज्वलन्तीं दीप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपौवहे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मनीमीं शरणं प्रपद्ये लक्ष्मीर्मेनस्य तां स्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थौ वृक्षोऽथविल्लभः तस्य फलानि तपसानुबन्तो या अन्तरायाश्च वाया अलक्ष्मी उपेतु मां देवशः कीर्तिश्च मणिना सह प्रादुर्भूतो तु राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे च्युत्पिपाशामलां देशामलक्ष्मीं नाशयाम्यहम् अभूतिम् अस्मरिद्धिं च सर्वां नृणुमे गृहात् गन्धद्वारां दुरादष्टां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां तामिहोपवहे श्रियम् मनसः कामवाकोतिं वाच सत्यमसि मयि पशूनारूपमन्यश्च मयि श्रीस्त्रियतां यश कर्दमेन प्रजाभूता मयि सम्भव कर्दमाश्रयं वासय मे कुले मातरं पद्ममालिनीम् आपस्पृशन्तु स्निग्धानि चिकलितावत मे गृहे निज देवीं मातरं त्रयं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः करणीं यष्टिं सुवर्णा हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो महावः ताम आवह जातवेदो लक्ष्मीं मनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दासोऽस्त्वानविन्देयं पुरुषानः या शुचीक्रियतो भूत्वा जुहुयादाजमन्वहम् सूक्तं पञ्चदशसञ्च श्रीकामः सततं